अरण्यकाण्डे चतुर्थः सर्गः। क्रियमाणौ तु काकुत्स्थौ दृष्ट्वा सीता रघोत्तमौ उच्चैश्वरेण चुक्रोश प्रगृह्य सुभगाभुजौ। एष दाशरथी रामः सत्यवान् शीलवान् शुचिः रक्षसा रौद्ररूपेण क्रियते सह लक्ष्मणः। मां वृक्षा भक्षयिष्यन्ति शार्दूलद्वीपिनस्तथा मां करोऽसृजकाकुत्स्थौ नमस्ते राक्षसोस्तमः। तस्य तद्वचनं श्रुत्वा वैदेह्या रामलक्ष्मणौ वेगं प्रचक्रतुर्वीरौ वधे तस्य दुरात्मनः। तस्य रौद्रस्य सौमित्रिः सव्यं बाहुं पभञ्जः रामस्तु दक्षिणं बाहुं तरसा तस्य रक्षसः। सभग्नबाहुः संविघ्नपपातासु विमूर्छितः धरण्यां मेघशङ्कासु वज्रभिन्न इवाचलः। मुष्टिभिर्बाहुभिर्पद्भिः सूदयन्तौ तु राक्षसम् उद्यम्योद्यम्य चाप्येनं स्तण्डिले निष्पिपेशतुः। सविद्धो बहुविद्बाणैः खड्गाभ्यां च परीक्षतः निस्पिष्टो बहुधा भूमौ न ममारर्ष राक्षसः। तं प्रेक्ष्य रामः सुप्रुषमवध्यमचलोपमं भयेष्वभयदः श्रीमानिदं वचनमब्रवीतु। तपसा पुरुषव्याघ्रराक्षसोऽयं न शक्यते शस्त्रेण युधि निचेतुं राक्षसं निघनावहे। कुञ्जरस्यैव रौद्रस्य राक्षसस्यास्य लक्ष्मण वनेऽस्मिन् सुमहाश्वभ्रं खन्यतां रौद्रवर्चसः। इत्युक्त्वा लक्ष्मणं रामः प्रधरः खन्यतामिति तस्थौ विराधमाक्रम्य कण्ठे पादेन वीर्यवान्। तच्छ्रुत्वा राघवेणोक्तं राक्षसः प्रसृतं वचः इदं प्रोवाच काकुत्स्थं विराधः पुरुषर्षभम् हतोऽहं पुरुषव्याघ्र शक्रतुल्यबलेन वै मया तु पूर्वं त्वं मोहान्नग्नातः पुरुषर्षभ। कौसल्यासु प्रजास्तात रामस्त्वं विदितो मया वैदेही च महाभागा लक्ष्मणश्च महायशाः। अभिशापादकं घोरां प्रविष्टो राक्षसीं तनुम् तुम्भुरुर्नाम गन्धर्वक्षप्तो वैश्रवणेन हि प्रसाद्यमानश्च मया सोऽब्रवीन् मां महायशाः। यदा दाशरथी रामस्त्वां वदिष्यति संयुगे तथा प्रकृतिमापन्नो भवान् स्वर्गं गमिष्यति। अनुपस्थीयमानो मां सकृद्रो व्याजकारः इति वैश्रवणो राजा रम्भासक्तमुवाचः। तव प्रसादान्मुक्तोऽहमभिशापः सुदारुणात् भुवनं स्वं गमिष्यामि स्वस्तिवोऽस्तु परं तपः। इतो वसति धर्मात्मा शरभङ्गः प्रतापवान् अध्यर्थया योजने तातमहर्षिः सूर्यसंनिभः। तं क्षिप्रमधिगच्छ त्वं सती श्रेयोभिदास्यति। अवटे चापि मां राम निक्षिप्य कुशली व्रजा रक्षसां गतसत्त्वानामीश धर्मः सनातनः। अवटे ये निधीयन्ते तेषां लोकाः सनातनाः। एवमुक्त्वा तु काकुत्स्थं विराधः शरपीडितः बभूव स्वर्गसम्प्राप्तो न्यस्तदेहो महाबलः। तच्छ्रुत्वा राघवो वाक्यं लक्ष्मणं व्याधिदेशः कुञ्जरस्यैव रौद्रस्य राक्षसस्यास्य लक्ष्मण
वनेऽस्मिन् सुमहान् स्वभ्रकन्यतां रौद्रकर्मणः इत्युक्त्वा लक्ष्मणं रामः प्रधरकन्यतामिति तस्थौ विराधमाक्रम्य कण्ठे पादेन वीर्यवान् ततः कनित्रमादाय लक्ष्मणः स्वभ्रमोत्तमम् अकनत्पार्श्वतस्तस्य विराधस्य महात्मनः तं मुक्तकण्ठमुत्क्षिप्य शङ्कुकर्णं महास्वनं विराधं प्राक्षिपश्वभ्रीनदस्तं भैरवस्वनं तमाहवे दारुणमासु विक्रमौ स्थिरावुभौ संयति रामलक्ष्मणौ मुदान्वितौ चिक्षिपतुर्भयावहं नदन्तमुक्षिप्य बलेन राक्षसम् अवध्यतां प्रेक्ष महासुरस्य तौ सितेन शस्त्रेण तदा नरर्षभौ समर्त्य चात्यर्थविशारदावुभौ बिली विराधस्य वधं प्रचक्रुतु स्वयं विराधेन हि मृत्युमात्मना प्रसह्य रामेण यथार्थमीप्सितः निवेदितः काननचारिणा स्वयं न मे वधशस्त्रकृतो भवेदिति तदेव रामेण निशम्य भाषितं कृतामतिस्तस्य बिलप्रवेशने बिलं च तेनातिबलेन रक्षसां प्रवेश्यमानेन वनं विनादितं प्रकृष्टरूपाविव रामलक्ष्मणौ विराधमूर्व्यां प्रदरे निपात्यतम् सनन्दतुर्वीतभयौ महावने बिलाभिरन्तर्ददतुश्च राक्षसं ततस्तुतौ काञ्चनचित्रकार्मुकौ निहत्य रक्षः परिगृह्य मैथिलीं विजह्रातुस्तौ मुदितौ महावने दिवि स्थितौ चन्द्रदिवाकराविव इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे 4th सर्गः।